ॐ सहस्रारहुं फट् इति शङ्खं प्रक्षाल्य त्वं पुरा सागरोत्पन्ना विष्णुना विधृतः करे प्रणतः सर्वदेवैश्च पाञ्चजन्य नमोऽस्तु ते। गर्भादेवारी नारीणां विशीर्यन्ते सहस्रधा तव नादेन पाताले पाञ्चजन्य नमोऽस्तु ते। दर्शनादेव शङ्खस्य किं पुनः स्पर्शनेन च विलयं यान्ति पापानि तमः सूर्योदये तद्यथा नत्वा शङ्खं करे सृष्ट्वा मन्त्रेणानेन वैष्णवः यस्नापयति गोविन्दं तस्य पुण्यमनन्तकम्। शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदैवतं पृष्ठे प्रजापतिर्वेधा अग्रे गङ्गा सरस्वती। त्रैलोक्ये यानि तीर्थानि वासुदेवस्य चाज्ञया शङ्खे तिष्ठन्ति विप्रेन्द्र तस्मात् शङ्खं प्रपूजयेत्। ॐ भूर्भुवः स्वः।